ॐ श्री सत्यनारायणाय नमः। एकदा नैमिषारण्ये ऋषयः शौनकादयः प्रपच्छुर्मुनयः सर्वे सूतं पौराणिकं खलु। व्रतेन तपसा किं वा प्राप्यते वाञ्छितं फलं। तत्सर्वं श्रोतुमिच्छामः कथयस्व महामुने। नारदेनैव सम्पृष्टो भगवान् कमलापतिः सुरर्षयथैवाह तच्छृणुद्व समाहिताः। एकदा नारदो योगी परानुग्रहकाङ्क्षया पर्यटन् विविधान् लोकान् मर्त्यलोकमुपागतः। ततो दृष्ट्वा जनान् सर्वान् नानाक्लेशसमन्वितान् नानायोनिसमुत्पन्नान् क्लिश्यमानान् स्वकर्मभिः। केनोपायेन चैतेषां दुःखनाशो भवेद्ध्रुवम् इति संचिन्त्य मनसा विष्णुलोकं गतस्तदा। तत्र नारायणं देवं शुक्लवर्णं चतुर्भुजं शङ्खचक्रगदापद्म वनमालाभिभूषितं। दृष्ट्वा तं देवदेवेशं स्तोतुं समुपचक्रमे। नमो वाङ्मनसातीत रूपायानन्तशक्तये आदिमध्यान्तहीनाय निर्गुणाय गुणात्मने सर्वेषामादिभूताय भक्तानामार्तिनाशिने। श्रुत्वा स्तोत्रं ततो विष्णुर्नारदं प्रत्यभाषत। किमर्थमागतोऽसि त्वं किं ते मनसि वर्तते कथयस्व महाभाग तत्सर्वं कथयामि ते। मर्त्यलोके जनाः सर्वे नानाक्लेशसमन्विताः नानायोनिसमुत्पन्नाः पच्यन्ते पापकर्मभिः। तत्कथं समयेन्नाथ लघुपायेन तद्वद। श्रोतुमिच्छामि तत्सर्वं कृपास्ति यदि ते मयि। साधु पृष्टं त्वया वत्स लोकानुग्रहकाङ्क्षया यत्कृत्वा मुच्यते मोहात् तच्छृणुष्व वदामि ते। व्रतमस्ति महत् पुण्यं स्वर्गे मर्त्ये च दुर्लभं। तव स्नेहमया वत्सः प्रकाशः क्रियतेऽधुना। सत्यनारायणस्यैव व्रतं सम्यग् विधानतः कृत्वा सद्यः सुखं भुक्त्वा परत्र मोक्षमाप्नुयात्। तच्छ्रुत्वा भगवद्वाक्यं
नारदो मुनिरब्रवीत् किं फलं किं विधानं च कृतं केनेव तद्व्रतं तत्सर्वं विस्तराद् ब्रूहि कदा कार्यं व्रतं प्रभु दुःखशोकादिशमनं धनधान्यप्रवर्धनं सौभाग्यसन्ततिकरं सर्वत्र विजयप्रदं यस्मिन् कस्मिन् दिने मर्त्यो भक्तिश्रद्धासमन्वितः सत्यनारायणं देवं यजेच्चैव निशामुखे ब्राह्मणैर्बान्धवश्चैव सहितो धर्मतत्परः नैवेद्यं भक्तितो दद्यात् सपादं भक्ष्यमुत्तमं रम्भाफलं घृतं क्षीरं गोधूमस्य च चूर्णकम् अभावे शालिचूर्णं वा शर्करा वा गुडस्तथा सपादं सर्वभक्ष्याणि चैकीकृत्य निवेदयेत् विप्राय दक्षिणां दद्यात् कथां श्रुत्वा जनैः सह ततश्च बन्धुभिः सार्धं विप्राश्च प्रतिभोजयेत् प्रसादं भक्षयेत् भक्त्या नृत्यगीतादिकं चरेत् ततश्च स्वगृहं गच्छेत् सत्यनारायणं स्मरन् एवं कृते मनुष्याणां वाञ्छासिद्धिर्भवेद्ध्रुवं विशेषतः कलियुगे लघुपायोऽस्ति भूतले। एकदा नैमिषारण्ये ऋषयः शौनकादयः प्रपच्छुर्मुनयः सर्वे सूतं पौराणिकं खलु व्रतेन तपसा किं वा प्राप्यते वाञ्छितं फलं तत्सर्वं श्रोतुमिच्छामः कथयस्व महामुने। नारदेनैव सम्पृष्टो भगवान् कमलापतिः सुरर्षयथैवाह तच्छृणुध्व समाहिताः एकदा नारदो योगी परानुग्रहकाङ्क्षया पर्यटन् विविधान् लोकान् मर्त्यलोकमुपागतः ततो दृष्ट्वा जनान् सर्वान् नानाक्लेशसमन्वितान् नानायोनिसमुत्पन्नान् क्लिश्यमानान् स्वकर्मभिः केनोपायेन चैतेषां दुःखनाशो भवेद्ध्रुवम् इति सञ्चिन्त्य मनसा विष्णुलोकं गतस्तदा तत्र नारायणं देवं शुक्लवर्णं चतुर्भुजं शङ्खचक्रगदापद्म वनमालाभिभूषितं दृष्ट्वा तं देवदेवेशं स्तोतुं समुपचक्रमे
क्रमे नमो वाङ्मनसातीत रूपायानन्तशक्तये आदिमध्यान्तहीनाय निर्गुणाय गुणात्मने सर्वेषामादिभूताय भक्तानामार्तिनाशिने श्रुत्वा स्तोत्रं ततो विष्णुर्नारदं प्रत्यभाषत किमर्थमागतोऽसि त्वं किं ते मनसि वर्तते कथयस्व महाभाग तत्सर्वं कथयामि ते मर्त्यलोके जनाः सर्वे नानाक्लेशसमन्विताः नानायोनिसमुत्पन्नाः पच्यन्ते पापकर्मभिः तत्कथं समयेनाथ लघुपायेन तद्वद श्रोतुमिच्छामि तत्सर्वं कृपास्ति यदि ते मयि साधु पृष्टं त्वया वत्स लोकानुग्रहकाङ्क्षया यत्कृत्वा मुच्यते मोहात् तच्छृणुष्व वदामि ते व्रतमस्ति महत् पुण्यं स्वर्गे मर्त्ये च दुर्लभं तव स्नेहमया वत्सः प्रकाशः क्रियतेऽधुना सत्यनारायणस्यैव व्रतं सम्यग्विधानतः कृत्वा सद्यः सुखं भुक्त्वा परत्र मोक्षमाप्नुयात् तच्छ्रुत्वा भगवद्वाक्यं नारदो मुनिरब्रवीत् किं फलं किं विधानं च कृतं केनैव तद्व्रतं तत्सर्वं विस्तराद् ब्रूहि कदा कार्यं व्रतं प्रभो दुःखशोकादिशमनं धनधान्यप्रवर्धनं सौभाग्यसन्ततिकरं सर्वत्र विजयप्रदं यस्मिन् कस्मिन् दिने मर्त्यो भक्तिश्रद्धासमन्वितः सत्यनारायणं देवं यजेच्चैव निशामुखे ब्राह्मणैर्बान्धवश्चैव सहितो धर्मतत्परः नैवेद्यं भक्तितो दद्यात् सपादं भक्ष्यमुत्तमं रम्भाफलं घृतं क्षीरं गोधूमस्य च चूर्णकम् अभावे शालिचूर्णं वा शर्करा वा गुडस्तथा सपादं सर्वभक्ष्याणि चैकीकृत्य निवेदयेत् विप्राय दक्षिणां दद्यात् कथां श्रुत्वा जनैः सह ततश्च बन्धुभिः सार्धं विप्रांश्च प्रतिभोजयेत् प्रसादं भक्षयेत् भक्त्या नृत्यगीतादिकं चरेत् ततश्च स्वगृहं गच्छेत्
नारायणं स्मरन् एवं कृते मनुष्याणां वाञ्छासिद्धिर्भवेद्ध्रुवं विशेषतः कलियुगे लघुपायोऽस्ति भूतले।